रूपं जलौकसाम् नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतम् न ते रविन्दाक्षपदोपसर्पणम् मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हीनः इति श्रीमद्भागवते चतुर्विंशतितमोऽध्याये श्रीमत्स्य स्तोत्रम् ज्ञानं त्वं भगवान् साक्षात् प्रधानपुरुषेश्वरः अनुग्रहाय भूतानां धत्से रूपं जलौकसा नमस्ते पुरुषर्षभस्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यं ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतम् न ते रविन्दाक्षपदोपसर्पणम् मृषा भवेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हीनः ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः ॐ मत्स्याय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ मत्स्याय नमः ॐ विष्णवे नमः ॐ नमो भगवते वासुदेवाय ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः ॐ मत्स्याय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ मत्स्याय नमः ॐ विष्णवे नमः ॐ नमो भगवते वासुदेवाय ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः ॐ
ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ मत्स्याय नमः ॐ विष्णवे नमः ॐ नमो भगवते वासुदेवाय ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः ॐ मत्स्याय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ मत्स्याय नमः ॐ विष्णवे नमः ॐ नमो भगवते वासुदेवाय ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः ॐ मत्स्याय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ मत्स्याय नमः ॐ विष्णवे नमः ॐ नमो भगवते मग्ने मेरो पतति तपने तोयबिन्दाविवेन्दौ अन्तर्लीने जलधिसलिले व्याकुले देवलोके मात्स्यं रूपं मुखपुटतटा कृष्टनिर्मुक्तवार्धि श्रीकान्तस्य स्थलजलगतं वेत्त्यलक्ष्यं पुनातु वियत्पुच्छातुच्छोच्छलितजलगर्भं निधिर्पाम् अपान्नाथः पाथः पृथुललवदुस्थो वियदभूत् निधिर्भासामौर्वो दिनपतिरभूदौर्वदहनः चलत्काय यस्मिन् स जयति हरिर्मीनवपुषा जियासु शकुलाकृतेर्भगवतः उच्छच्छटाच्छोटनात् उद्यन्तः शतचन्द्रिताम्बरतलं ते बिन्दवः सैन्धवा येर्व्यावृत्य पतद्भिरौर्वशिखिनस्तेजो जटालं वपुः पानाद्मानवशादरोचकरुजां चक्रे चिरायास्पदम् दिश्याद्वः शकुलाकृतिः स भगवान्नैश्रेयसीं सम्पदं यस्य स्फूर्जदतुच्छपुच्छशिखरप्रेङ्खोलनक्रीडनैः विश्वग्वार्धिसमुच्छलज्जलभरेर्मन्दाकिनी सङ्गतैः गङ्गासागरसङ्गमप्रणयिनी जाता विहाय स्थली मायामीनतनोस्तनोतु भवतां पुण्यानि पङ्कस्थितिः पुच्छाच्छोटसमुच्छलज्जलगुरुप्राग्भाररिक्
मध्यसङ्कटतया पर्याप्तकष्टस्थिते वेदोद्धारपरायणस्य सततं नारायणस्य प्रभोः जृम्भाविस्तृतवक्त्रपङ्कजविधेर्हित्वा श्रुतिसागरे लीनं त्रस्तसमस्तनग्रनिकरं शङ्खं जघानाजिरे उच्छोत्क्षिप्तजलोत्करैः प्रतिदिशं सन्तर्प्य यो वैधरां पायाद्वः समृणालकोमलतनुर्मीनाभिधानो हरिः हं हो मीनतनो हरे किमुदधे किं वेपसे शैत्यतः स्विन्नः किं वडवानलात् पुलकितः कस्मात् स्वभावादहम् इत्थं सागरकन्यकामुखशशिव्यालोकनेनाधिक प्रोद्यत्कामजचिह्ननिह्नुति परः शौरिः शिवायास्तु वः पुच्छं चेदहमुन्नयाम्यनवधिस्तुच्छो भवेदम्बुधि क्रीडां चेत्कलये मनागपि जले पीडा परं यादसां निस्पन्दो भृशमामृशन्निति भरब्रह्माण्ड भाण्डक्षय शोभाकुञ्चितवेष एष भगवान् प्रीणातु मीनाकृतिः चन्द्रादित्योरुनेत्रः कमलभवस्फारपृष्ठप्रतिष्ठो भास्वत्कालाग्निजिह्म पृथुलगलगुहादृष्टनिःशेषविश्वः अद्भिः उच्छोत्थिताभिश्चकितसुरवधूनेत्र संसूचिताभिः मत्स्यश्छिन्नाभिवेलं गगनतलमलं क्षालयन्वः पुनातु यं दृष्ट्वा मीनरूपं स्फुरदनलशिखायुक्तसंरक्तनेत्रं लोलद्विस्तीर्णकर्णक्षुभितजलनिधिं नीलजीमूतवर्णम् श्वासोच्छ्वासानिलोघैः प्रचलित गगनं पीतवारिं मुरारिं विमूढो भूत्सशङ्खः स भवतु भवतां भूतये मीनरूपः दिङ्मूढं तं सुरारिं किल शितदशनैः पीड्यमानं रटन्तं हृत्वा तीरे पयोधे करतलकलितं पूरयामास शङ्खम् नादेनाक्षोभ्य विश्वं प्रमुदित विबुधं त्रस्तदैत्यं सदेवै दत्तार्घः पद्मयोने प्रहसितवदनः पातु वो दत्तवेदः इति मत्स्यस्तुतिः सम्पूर्णा। ॐ शुक्लाम्बरधरम् विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् मत्स्यरूपं विभुं वन्दे तत्त्वज्ञानप्रदायकम्। भीष्म उवाच जगत्प्रभुं मत्स्यमूर्तिम् अनादिं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण ज्ञानसिद्धिं च विन्दति। प्रलयार्णवमध्यस्थम् स्वर्णशृङ्गविराजितं वेदोद्धरणसन्नद्धं मत्स्यमूर्तिं नमाम्यहं। सत्यव्रतपरित्राता सप्तर्षिगणसेवितः वासुकिपाशबद्धाक्षः रक्षतु नः परेश्वरः। मत्स्यो महामत्स्यवपुः सत्यव्रतपरायणः जलौकाज्ञानरूपश्च प्रधानपुरुषेश्वरः। वेदोद्धर्ता हयग्रीव निग्रही वेदरक्षकः प्रलयाम्भोधिसञ्चारी सप्तर्षिगणपालकः। महाशृङ्गी हेमशृङ्गः वासुकिपाशधारकः
मनुपालः कृतमालतीरवासी दयाकरः भूगर्भो जगदाधारः प्रलयान्तकृत् अव्ययः अनन्तरूपो विश्वात्मा भक्तानामभयप्रदः शङ्खचक्रधरो देवः कमण्डलुनिवासकः वर्धमानवपुः श्रीमान् समुद्रालय सारथिः वेदनारायणो धीर प्रज्ञारूपः पुरातनः दशावतार प्रथम लोककल्याणकारकः महालयं बोधिर्वश्यौ मनोमन्त्राद्यगोचरः शान्तानन्दः सुरेशानां मोक्षदो भक्तवत्सलः सत्ययुगावतारो ध्येय पृथुशृङ्ग प्रतापवान् मन्त्रार्थवित्कृतक्षेम पुण्यश्लोको जगत्पतिः मत्स्यावतार श्रीमान् व्याप्तो वायुरधोक्षजः क्षीराम्बुधिशयो देव सत्यसङ्कल्पहिषुमा सर्ववेदोमयशास्त्रो महाप्रश्नविभञ्जनः सिद्धार्थ सिद्धिमन्त्रश्च सुखद सत्यविक्रमः हिरण्यनाभः सुतपा प्रजापतिर्निरञ्जनः प्राणप्रद प्राणरूप प्रलयाग्निशमनकः अमृताशो अमृतवपु सर्वज्ञ सर्वतोमुखः वासुदेव परब्रह्म सत्यधर्मपरायणः मूलदेवो महादेवो देवभृद्गुरुरव्ययः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः नवयुगादिप्रथमश्च सर्वपापविमोचनः शान्तसत्त्वगुणोपेतो मङ्गलं परमशिव जलमध्यगतिर्विश्व सत्यव्रतसुहृद्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः संसारसेतुर्भगवान् भूतभव्यभवन्नाथ कामदः कामकृत्कान्ति कान्तः कामप्रदः प्रभुः सर्वशास्त्रभृतां धरो नित्यशुद्धो जलेश्वरः मन्मनो मनुवाक्यस्त सर्वभूतमहेश्वरः प्रलयकाण्डशमन सर्वशक्तिविनिर्मित ॐ मत्स्यो देवदेवेश परिपालकः లోని తరువాతి 8 శ్లోకములు సప్తర్షిగణ సంరక్షి సత్యవ్రతపరాయణ నౌకాసారథిరక్షోభ్య ప్రళయార్ణవ సంచరః हेमशृङ्गधरो देवो वासुकीपाशन्त्रितः वेदोद्धरणसंसिद्धः सत्यधर्मप्रतिष्ठितः हयग्रीवनिहन्ता च ज्ञानविज्ञानदायकः महाप्रलयमध्यस्थः सर्वभूतभृदव्ययः मनुरक्षः कृतमाला तीरवासी दयाकरः मन्त्रार्थ
पदार्थविद्विधिज्ञश्च जगत्संरक्षणोद्यतः प्रलयार्कसमप्रख्य सर्ववेदमयः प्रभुः सत्ययुगावतारोऽद्य पुण्यश्लोकः परात्परः अमृतेशो जलौकाश्च महामीनवपुर्धरः सृष्टिस्थितिलयेशानः प्रधानपुरुषेश्वरः सर्वज्ञः सर्वतोभद्रः परमात्मा सनातनः भक्तानां भयहारी च मोक्षमार्गानुदर्शकः अनन्तशक्तिरक्षय्यः प्रलयाग्निनिवारकः वेदमयधरो देवः सप्तर्षिगणपालकः जलमध्यगत श्रीमान् सर्वशास्त्रविशारदः मनुवंशप्रतिष्ठाता धर्मरक्षाविशारदः हेमवर्णप्रकाशात्मा महाकारुण्यसमुद्रकः वासुदेवः परं ब्रह्म सत्यधर्मपरायणः विश्वयोनिर्विश्वमूर्तिर्विश्वात्मा विश्वभावनः प्रलयान्तकरः श्रीमान् सर्वदेवेश्वरेश्वरः महाशृङ्गी हेमशृङ्गो वेदविद्याप्रवर्तकः सप्तर्षिज्ञानदाता च मनुपालन तत्परः हिरण्यवर्णो हरिशान्तः सर्वपापविमोचनः प्रलयाम्भोनिधिसारः सत्यसङ्कल्पैश्वरः अनन्तनामरूपश्च सर्वमङ्गलदायकः ज्ञानमुद्राधरः श्रीमान् समुद्रालयसारथिः सर्वदेवमय साक्षी सर्वविद्यासमुद्धरः धर्मसेतुर्धर्मधारी प्रलयकालरक्षकः महासत्त्वो महावीर्यो महातेजो महानिधिः मत्स्यरूपधरो विष्णुः सत्यव्रतसुहृद्वरः वेदनारायणो धीरो वेदमन्त्रार्थगोचरः सकलपापहर श्रीमान् सर्वभूतहिते रतः नित्यशुद्धो नित्यमुक्तो नित्यज्ञानप्रकाशकः प्रलयार्णवमध्यस्थः सप्तर्षिहितकारकः मनुपालनसन्नद्धः सर्वज्ञानमयः प्रभुः हयग्रीवशिरोहर्ता वेदविद्याप्रकाशकः जगदाधारभूतश्च सर्वलोकमहेश्वरः मत्स्यमूर्तिर्महादेवः प्रलयान्तकृदव्ययः अनन्तरूपो विश्वात्मा भक्तानामभयप्रदः शङ्खचक्रधरो देवः कमण्डलुनिवासकः श्रुतिशृङ्गी वेदवेद्यः सत्यव्रतसुरक्षकः नौकापाशधरो देवः प्रलयाम्भोनिधिस्थितः हयग्रीवशिरोहन्ता वेदविद्याप्रवर्तकः ज्ञानमुद्राधर श्रीमान् सृष्टिचक्रनियामकः बीजराशिपरित्राता सर्वप्राणिहिते रतः
कृतमालातीरवासी मनुपुत्रप्रवर्धनः कमण्डलुनिवासज्ञः शफरीरूपधारकः अनन्तरूपो विश्वज्ञः सर्वशक्तिसमन्वितः समुद्रजलसञ्चारी प्रलयार्कसमद्युतिः सत्यधर्मप्रतिष्ठाता युगधर्मानुपालकः सप्तर्षिवचनस्थायी वासुकीपाशयन्त्रीतः प्रलयाग्निनिवारकः शान्तसत्त्वगुणोज्ज्वलः स्वर्णशृङ्गधरो मूर्तिः जगत्संरक्षणोद्यतः ज्ञानविज्ञानदाता च मोक्षमार्गानुदर्शकः धर्मसेतुः परन्धामः सर्ववेदमयो विभुः प्रलयार्णवमध्यस्थः सकलपापविमोचनः महाशफरवपुश्रीः मनुवंशप्रतिष्ठितः सकलजीवभृद्देव सर्वलोकमहेश्वरः मन्त्रविन्मन्त्ररूपश्च ज्ञानसिद्धिप्रदायकः दशावतारप्रथमः लोककल्याणकारकः प्रलयान्तकृत् अव्यय जगदाधारधारकः हेमवर्णप्रकाशात्मा महाकारुण्यसागरः सत्यव्रतप्रियो देव मनुरक्षकनित्यगः वेदसंरक्षणपरो हयग्रीवनिग्रही जलौकाज्ञानरूपश्च समुद्रालय सारथिः वासुकीपाशबद्धाक्ष रक्षतु न परेश्वरः अनन्तशक्तिसम्पन्नः प्रलयाम्भोधिसञ्चरः युगप्रवृत्तिहेतुश्च धर्मरक्षाविशारदः स्वर्णशृङ्गी श्रुतिज्ञश्च वेदविद्यासमुद्धरः सप्तर्षिगणपालश्च मनुपालनतत्परः हिरण्यवर्णो हरिश्च प्रलयान्तक अव्ययः ज्ञानदीपप्रकाशात्मा भक्तानामभयप्रदः सृष्टिस्थितिलयेशान प्रधानपुरुषेश्वरः महामीनवपुर्धारी सत्यव्रतपरायणः नित्यज्ञानप्रकाशी च सर्वपापविमोचनः मनुवंशप्रतिष्ठाता ज्ञानमुद्राविराजितः प्रलयकालरक्षश्च सर्वलोकहिते रतः वेदनारायणो धीरो वेदरक्षापरायणः हेमशृङ्गधरो विष्णु वासुकीपाशबन्धनः सप्तर्षिहितकृद्देव मनुपालनसन्नद्धः मत्स्यमूर्तिर्महादेव प्रलयाग्निनिवारकः अनन्तरूपो विश्वात्मा रक्षतु नः सनातनः हेमशृङ्गी जयाध्यक्ष सप्तर्षिगणसेवितः नौकासारथिरप्रेम्य प्रलयार्णवसञ्चरः वेदसंरक्षणोद्युक्तः हयग्रीवनिग्रही ज्ञानदाता महामत्स्य सर्वभूतमहेश्वरः सत्यव्रतप्रियो देव मनुवंशप्रवर्धनः बीजराशिपरित्राता सृष्टिस्थितिलयेश्वरः वासुकीपाशबद्धाक्षः महाशृङ्गविराजितः प्रलयान्तकृत् अव्यय
भक्तानामभयप्रदः महालयम्बोधिनिवास मनुपालकवर्धनः मनोमन्त्राद्यगोचर मन्त्रार्थवित्कृतक्षेमः दशावतार प्रथमः लोककल्याणकारकः वेदनारायणो धीर प्रज्ञारूपः पुरातनः जलौक ज्ञानरूपश्च प्रधानपुरुषेश्वरः समुद्रजलसञ्चारी प्रलयार्क समद्युतिः श्रुतिशृङ्गी वेदवेद्यः सप्तर्षिहितकारकः महाशफरवपुश्रीः सर्वविद्या समुद्धरः हेमवर्णप्रकाशात्मा महाकारुण्यसागरः नित्यज्ञानप्रकाशी च सर्वपापविमोचनः बीजसङ्ग्रहकृद्देव मनुपालन तत्परः युगधर्मानुपालकः प्रलयकाण्डशमनः शङ्खचक्रधरो देव कमण्डलुनिवासकः अनन्तशक्तिसम्पन्नः सर्वदेवेश्वरेश्वरः सत्ययुगावतारोऽद्य पुण्यश्लोकः परात्परः जगदाधारभूतश्च सर्वलोकहितेरतः वेदरक्षापरो विष्णुः हयग्रीव शिरोहरः ज्ञानमुद्राधर श्रीमान् सृष्टिचक्रनियामकः मत्स्यपुराणसंवेद्यः सप्तर्षि ज्ञानदायकः समुद्रालय सारथि सत्यव्रत सुहृद्वरः अनन्तरूपो विश्वात्मा नित्यमुक्तो निरञ्जनः प्रलयाग्निनिवारक शान्तसत्त्व गुणोज्ज्वलः स्वर्णशृङ्गधरो मूर्तिः मनुपालक वर्धनः वेदमयधरो देवः सप्तर्षि गणपालकः मनुपुत्र प्रवर्धन सकलजीव भृद्देवः प्रलयाम्भोधि सञ्चारी सत्यसङ्कल्प ईश्वरः दशावतारमूलात्मा लोकपालन दीक्षितः वेदोद्धरण संसिद्ध प्रधानपुरुषेश्वरः वासुकी पाशबद्धाक्ष महाशृङ्गी महानिधिः प्रलयार्णव मध्यस्थ सर्वभूत हृदव्ययः ज्ञानविज्ञानदाता च मोक्षमार्गानुदर्शकः मनुवंशप्रतिष्ठाता धर्मरक्षाविशारदः महासत्त्वो महावीर्यो महातेजो महामतिः मत्स्यरूपधरो विष्णु सत्यव्रत परायणः सत्यव्रतमनुत्राता श्रुतिबीजपरिग्रहः शङ्खचक्रगदाधारी प्रलयार्णवमध्यगः महाशृङ्गी हेमवर्णः सप्तर्षिगणपालकः वासुकी पाशबद्धाक्ष सर्वलोकमहेश्वरः हयग्रीवशिरोहर्ता वेदविद्याप्रवर्तकः कृतमाला तटवासी सत्ययुग प्रवर्तकः समुद्रजलसञ्चारी महाशफरविग्रहः ज्ञानमुद्राधरः श्रीमान् सर्वदेव नमस्कृतः प्रलयान्तकृत् अव्ययः जगदाधारधारकः मनुवंशप्रतिष्ठाता धर्मसेतुः परात्परः वेदोद्धर्ता वेदवेद्य वेदमन्त्रार्थगोचरः सकलजीवपरित्राता सृष्टिस्थितिलयेश्वरः कमण्डलुनिवासः
निवासज्ञः वर्धमानवपुः प्रभुः सत्ययुगावतारोऽद्यः पुण्यश्लोकः दयाकरः नौकासारथिरक्षोभ्यः प्रलयाग्निनिवारकः सप्तर्षिज्ञानदाता च भक्तानामभयप्रदः श्रुतिबीजपरित्राता समुद्रालयसारथिः अनन्तशक्तिसम्पन्नः सर्वदेवेश्वरेश्वरः मत्स्यमूर्तिर्महादेवः प्रलयार्कसमद्युतिः नित्यज्ञानप्रकाशी च सकलपापविमोचनः हेमशृङ्गधरो विष्णु वासुकीपाशयन्त्रितः सप्तर्षिवचनस्थायी मनुपुत्रप्रवर्धनः प्रलयार्णवमध्यस्थ सर्वभूतभृदव्ययः ज्ञानविज्ञानदाता च मोक्षमार्गानुदर्शकः वेदनारायणो धीर प्रज्ञारूपः पुरातनः दशावतार प्रथम लोककल्याणकारकः जलौकाः ज्ञानरूपश्च प्रधानपुरुषेश्वरः सत्यधर्मप्रतिष्ठाता युगधर्मानुपालकः हयग्रीवनिहन्ता च वेदरक्षापरायणः ज्ञानमुद्राविराजितः सृष्टिचक्रनियामकः बीजराशिपरित्राता सर्वप्राणिहितेरतः कृतमालातीरवासी मनुवंशप्रतिष्ठितः कमण्डलुनिवासज्ञः शफरीरूपधारकः अनन्तरूपो विश्वज्ञः सर्वशक्तिसमन्वितः समुद्रजलसञ्चारी प्रलयार्कसमद्युतिः सत्यधर्मप्रतिष्ठाता युगप्रवृत्तिहेतुकृत् सप्तर्षिगणसंरक्षी वासुकीपाशबन्धनः प्रलयान्तकृदव्यय जगदाधारधारकः स्वर्णशृङ्गधरो मूर्ति जगत्संरक्षणोद्यतः ज्ञानविज्ञानदाता च मोक्षमार्गानुदर्शकः धर्मसेतुः परन्धाम सर्ववेदमयो विभुः प्रलयार्णवमध्यस्थ सकलपापविमोचनः महाशफरवपुश्री मनुवंश प्रतिष्ठितः सकलजीवभृत्तेव सर्वलोकमहेश्वरः मन्त्रविन्मन्त्ररूपश्च ज्ञानसिद्धिप्रदायकः दशावतारमूलात्मा लोकपालनदीक्षितः श्रुतिशृङ्गी वेदवेद्यः सत्यव्रतसुरक्षकः नौकापाशधरो देव प्रलयाम्भोनिधिस्थितः हयग्रीवशिरोहन्ता वेदविद्याप्रवर्तकः ज्ञानमुद्राधर श्रीमान् सृष्टिचक्रनियामकः बीजसङ्ग्रहकृद्देव मनुपालनतत्परः युगधर्मानुपालकः प्रलयकान्दशवनः शङ्खचक्रधरो देव कमण्डलुनिवासकः अनन्तरूपो विश्वात्मा भक्तानामभयप्रदः इति
इति श्रीमत्स्य अवतार सहस्रनामस्तोत्रं सम्पूर्णम्। नूनं त्वं भगवान् साक्षाद्धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसाम्। नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतम्। न ते रविन्दाक्षपदोपसर्पणम् मृषा भावेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हीनः। इति श्रीमद्भागवते चतुर्विंशतितमोऽध्याये श्रीमत्स्य स्तोत्रम्। ज्ञानं त्वं भगवान् साक्षात् प्रधानपुरुषेश्वरः अनुग्रहाय भूतानां धत्से रूपं जलौकसाम्। नमस्ते पुरुषर्षभस्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यं ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतम्। न ते रविन्दाक्षपदोपसर्पणम् मृषा भवेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हीनः। ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः ॐ मत्स्याय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात्। ॐ मत्स्याय नमः ॐ विष्णवे नमः ॐ नमो भगवते वासुदेवाय ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः ॐ मत्स्याय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात्। ॐ मत्स्याय नमः ॐ विष्णवे नमः ॐ नमो भगवते वासुदेवाय ॐ नमो नारायणाय ॐ नमो नारायणाय
त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ मत्स्याय नमः ॐ विष्णवे नमः ॐ नमो भगवते वासुदेवाय ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः ॐ मत्स्याय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ मत्स्याय नमः ॐ विष्णवे नमः ॐ नमो भगवते वासुदेवाय ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः ॐ मत्स्याय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमातृमृतात् ॐ मत्स्याय नमः ॐ विष्णवे नमः ॐ नमो भगवते मग्ने मेरो पतति तपने तोयबिन्दाविवेन्दौ अन्तर्लीने जलधिसलिले व्याकुले देवलोके मात्स्यं रूपं मुखपुटतटाकृष्टनिर्मुक्तवार्धि श्रीकान्तस्य स्थलजलगतं वेत्त्यलक्ष्यं पुनातु वियत्पुच्छातुच्छोच्छलितजलगर्भं निधिर्पाम् अपान्नाथः पाथः पृथुललवदुस्थो वियदभूत् निधिर्भासामौर्वो दिनपतिरभूदौर्वदहनः चलत्काये यस्मिन् स जयति हरिर्मीनवपुषा जियासु शकुलाकृतेर्भगवतः उच्छच्छटाच्छोटनात् उद्यन्तः शतचन्द्रिताम्बरतलं ते बिन्दवः सैन्धवाः येर्व्यावृत्य पतद्भिरौर्वशिखिनस्तेजो जटालं वपुः पानाद्मानवशादरोचकरुजां चक्रे चिरायास्पदम् दिश्याद्वः शकुलाकृतिः स भगवान् नैश्रेयसीं सम्पदं यस्य स्फूर्जदतुच्छपुच्छशिखरप्रेङ्खोलनक्रीडनैः विश्वग्वार्धिसमुच्छलज्जलभरेर्मन्दाकिनी सङ्गतैः
गंगासागर संगम प्रणयिनी जाता विहाय स्थली मायामीनतनोस्तनोतु भवतां पुण्यानि पङ्कस्थितिः पुच्छाच्छोटसमुच्छलज्जल गुरुप्राग्भाररिक्तो दधेः पातालावट मध्य संकटतया पर्याप्त कष्टस्थिते वेदोद्धार परायणस्य सततं नारायणस्य प्रभोः जृम्भाविस्तृत वक्त्र पंकज विधेर्हित्वा श्रुति सागरे लीनं त्रस्त समस्त नग्रनिकरं शंखं जघानाजिरे उच्छोत्क्षिप्त जलोत्करैः प्रतिदिशं सन्तर्प्य यो वैधरां पायाद्वः समृणाल कोमलतनुर्मीनाभिधानो हरिः हम होमीनतनो हरे किमुदधे किं वेपसे शैत्यतः स्विन्नः किं वडवानलात् पुलकितः कस्मात् स्वभावादहम् इत्थं सागरकन्यकामुख शशिव्यालोकनेनाधिक प्रोद्यत्कामज चिह्ननिह्नुति परः शौरिः शिवायास्तु वः पुच्छं चेदहमुन्नयाम्यनवधिस्तुच्छो भवेदम्बुधि क्रीडां चेत्कलये मनागपि जले पीडा परं यादसां निस्पन्दो भृशमामृशन्निति भरब्रह्माण्ड भाण्डक्षय शोभा कुञ्चित वेश एष भगवान् प्रीणातु मीनाकृतिः चन्द्रादित्योरुनेत्रः कमलभव भवस्फार पृष्ठ प्रतिष्ठो भास्वत्कालाग्निजिह्म पृथुलगलगुहा दृष्टनिःशेष विश्वः अद्भिः पुच्छोत्थिताभिश्चकित सुरवधूनेत्र संसूचिताभिः मत्स्यश्चिन्नाभिवेलं गगनतलमलं क्षालयन्वः पुनातु यं दृष्ट्वा मीनरूपं स्फुरदनलशिखायुक्त संरक्तनेत्रं लोलद्विस्तीर्णकर्णक्षुभितजलनिधिं नीलजीमूतवर्णम् श्वासोच्छ्वासानिलोघैः प्रचलित गगनं पीतवारिं मुरारिं विमूढो भूत्सशङ्खः स भवतु भवतां भूतये मीनरूपः दिङ्मूढं तं सुरारिं किल शितदशनैः पीड्यमानं रटन्तं हृत्वा तीरे पयोधे करतलकलितं पूरयामास शङ्खम् नादेनाक्षोभ्य विश्वं प्रमुदित विबुधं त्रस्तदैत्यं सदेवै दत्तार्घः पद्मयोने प्रहसितवदन पातु वो दत्तवेद इति मत्स्य स्तुतिः सम्पूर्णा। ॐ शुक्लाम्बरधरम् विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् मत्स्यरूपं विभुं वन्दे तत्त्वज्ञानप्रदायकम्। भीष्म उवाच जगत्प्रभुं मत्स्यमूर्तिम् अनादिं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण ज्ञानसिद्धिं च विन्दति। प्रलयार्णवमध्यस्थं स्वर्णशृङ्गविराजितं वेदोद्धरणसन्नद्धं मत्स्यमूर्तिं नमाम्यहं। सत्यव्रतपरित्राता सप्तर्षिगणसेवितः वासुकिपाशबद्धाक्षः रक्षतु नः परेश्वरः। मत्स्यो महामत्स्यवपुः सत्यव्रतपरायणः जलौकाज्ञानरूपश्च प्रधानपुरुषेश्वरः। वेदोद्धरणसन्नद्धं
धर्ता हयग्रीव निग्रही वेदरक्षकः प्रलयाम्भोधिसञ्चारी सप्तर्षिगणपालकः महाशृङ्गी हेमशृङ्गः वासुकिपाशधारकः मनुपालः कृतमालतीरवासी दयाकरः भूगर्भो जगदाधार प्रलयान्तकृत् अव्ययः अनन्तरूपो विश्वात्मा भक्तानामभयप्रदः शङ्खचक्रधरो देवः कमण्डलुनिवासकः वर्धमानवपु श्रीमान् समुद्रालय सारथिः वेदनारायणो धीर प्रज्ञारूपः पुरातनः दशावतार प्रथम लोककल्याणकारकः महालयं बोधिर्वश्यौ मनोमन्त्राद्यगोचरः शान्तानन्दः सुरेशानां मोक्षदो भक्तवत्सलः सत्ययुगावतारो ध्येय पृथुशृङ्ग प्रतापवान् मन्त्रार्थवित्कृतक्षेम पुण्यश्लोको जगत्पतिः मत्स्यावतार श्रीमान् व्याप्तो वायुरधोक्षजः क्षीराम्बुधिशयो देव सत्यसङ्कल्पहिषुमा सर्ववेदोमयशास्त्रो महाप्रश्नविभञ्जनः सिद्धार्थ सिद्धिमन्त्रश्च सुखद सत्यविक्रमः हिरण्यनाभ सुतपा प्रजापतिर्निरञ्जनः प्राणप्रद प्राणरूप प्रलयाग्निशमनकः अमृताशो अमृतवपु सर्वज्ञ सर्वतोमुखः वासुदेव परब्रह्म सत्यधर्मपरायणः मूलदेवो महादेवो देवभृद्गुरुरव्ययः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः नवयुगादिप्रथमश्च सर्वपापविमोचनः शान्तसत्त्वगुणोपेतो मङ्गलं परमशिव जलमध्यगतिर्विश्व सत्यव्रतसुहृद्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः संसारसेतुर्भगवान् भूतभव्यभवन्नाथ कामद कामकृत्कान्ति कान्त कामप्रदः प्रभुः सर्वशास्त्रभृतां धरो नित्यशुद्धो जलेश्वरः मन्मनो मनुवाक्यस्त सर्वभूतमहेश्वरः प्रलयकाण्डशमन सर्वशक्तिविनिर्मित ॐ मत्स्यो देवदेवेश परिपालकः లోని తరువాతి 3 శ్లోకములు సప్తర్షిగణ సంరక్షి సత్యవ్రతపరాయణ నౌకాసారథిరక్షోభ్య ప్రళయార్ణవ సంచరః हेमशृङ्गधरो देवो वासुकीपाशन्त्रितः वेदोद्धरणसंसिद्धः सत्यधर्मप्रतिष्ठितः हयग्रीवनिहन्ता च ज्ञानविज्ञानदायकः महाप्रलयमध्यस्थः सर्वभूतभृदव्ययः
मनुरक्षः कृतमाला ईरवासी दयाकरः मन्त्रार्थविद्विधिज्ञश्च जगत्संरक्षणोद्यतः प्रलयार्कसमप्रख्य सर्ववेदमयः प्रभुः सत्ययुगावतारोऽद्य पुण्यश्लोकः परात्परः अमृतेशो जलौकाश्च महामीनवपुर्धरः सृष्टिस्थितिलयेशानः प्रधानपुरुषेश्वरः सर्वज्ञः सर्वतोभद्रः परमात्मा सनातनः भक्तानां भयहारी च मोक्षमार्गानुदर्शकः अनन्तशक्तिरक्षय्यः प्रलयाग्निनिवारकः वेदमयधरो देवः सप्तर्षिगणपालकः जलमध्यगतः श्रीमान् सर्वशास्त्रविशारदः मनुवंशप्रतिष्ठाता धर्मरक्षाविशारदः हेमवर्णप्रकाशात्मा महाकारुण्यसमुद्रकः वासुदेवः परं ब्रह्म सत्यधर्मपरायणः विश्वयोनिर्विश्वमूर्तिर्विश्वात्मा विश्वभावनः प्रलयान्तकरः श्रीमान् सर्वदेवेश्वरेश्वरः महाशृङ्गी हेमशृङ्गो वेदविद्याप्रवर्तकः सप्तर्षिज्ञानदाता च मनुपालन तत्परः हिरण्यवर्णो हरिशान्तः सर्वपापविमोचनः प्रलयाम्भोनिधिसारः सत्यसङ्कल्पैश्वरः अनन्तनामरूपश्च सर्वमङ्गलदायकः ज्ञानमुद्राधरः श्रीमान् समुद्रालयसारथिः सर्वदेवमय साक्षी सर्वविद्यासमुद्धरः धर्मसेतुर्धर्मधारी प्रलयकालरक्षकः महासत्त्वो महावीर्यो महातेजो महानिधिः मत्स्यरूपधरो विष्णुः सत्यव्रतसुहृद्वरः वेदनारायणो धीरो वेदमन्त्रार्थगोचरः सकलपापहर श्रीमान् सर्वभूतहिते रतः नित्यशुद्धो नित्यमुक्तो नित्यज्ञानप्रकाशकः प्रलयार्णवमध्यस्थः सप्तर्षिहितकारकः मनुपालनसन्नद्ध सर्वज्ञानमयः प्रभुः हयग्रीवशिरोहर्ता वेदविद्याप्रकाशकः जगदाधारभूतश्च सर्वलोकमहेश्वरः मत्स्यमूर्तिर्महादेवः प्रलयान्तकृदव्ययः अनन्तरूपो विश्वात्मा भक्तानामभयप्रदः शङ्खचक्रधरो देवः कमण्डलुनिवासकः श्रुतिशृङ्गी वेदवेद्यः सत्यव्रतसुरक्षकः नौकापाशधरो देवः प्रलयाम्भोनिधिस्थितः हयग्रीवशिरोहन्ता वेदविद्याप्रवर्तकः ज्ञानमुद्राधर श्रीमान् सृष्टिचक्रनियामकः
बीजराशि परित्राता सर्वप्राणिहिते रतः कृतमालातीरवासी मनुपुत्र प्रवर्धनः कमण्डलु निवासज्ञः शफरीरूपधारकः अनन्तरूपो विश्वज्ञः सर्वशक्तिसमन्वितः समुद्रजलसञ्चारी प्रलयार्कसमद्युतिः सत्यधर्मप्रतिष्ठाता युगधर्मानुपालकः सप्तर्षिवचनस्थायी वासुकीपाशयन्त्रीतः प्रलयाग्निनिवारकः शान्तसत्त्वगुणोज्ज्वलः स्वर्णशृङ्गधरो मूर्तिः जगत्संरक्षणोद्यतः ज्ञानविज्ञानदाता च मोक्षमार्गानुदर्शकः धर्मसेतुः परन्धामः सर्ववेदमयो विभुः प्रलयार्णवमध्यस्थः सकलपापविमोचनः महाशफरवपुश्रीः मनुवंशप्रतिष्ठितः सकलजीवभृद्देव सर्वलोकमहेश्वरः मन्त्रविन्मन्त्ररूपश्च ज्ञानसिद्धिप्रदायकः दशावतारप्रथमः लोककल्याणकारकः प्रलयान्तकृत् अव्यय जगदाधारधारकः हेमवर्णप्रकाशात्मा महाकारुण्यसागरः सत्यव्रतप्रियो देव मनुरक्षकनित्यगः वेदसंरक्षणपरो हयग्रीवनिग्रही जलौकाज्ञानरूपश्च समुद्रालय सारथिः वासुकी पाशबद्धाक्ष रक्षतु न परेश्वरः अनन्तशक्तिसम्पन्नः प्रलयाम्भोधिसञ्चरः युगप्रवृत्तिहेतुश्च धर्मरक्षाविशारदः स्वर्णशृङ्गी श्रुतिज्ञश्च वेदविद्यासमुद्धरः सप्तर्षिगणपालश्च मनुपालनतत्परः हिरण्यवर्णो हरिश्च प्रलयान्तक अव्ययः ज्ञानदीपप्रकाशात्मा भक्तानामभयप्रदः सृष्टिस्थितिलयेशान प्रधानपुरुषेश्वरः महामीनवपुर्धारी सत्यव्रतपरायणः नित्यज्ञानप्रकाशी च सर्वपापविमोचनः मनुवंशप्रतिष्ठाता ज्ञानमुद्राविराजितः प्रलयकालरक्षश्च सर्वलोकहिते रतः वेदनारायणो धीरो वेदरक्षापरायणः हेमशृङ्गधरो विष्णु वासुकी पाशबन्धनः सप्तर्षिहितकृद्देव मनुपालनसन्नद्धः मत्स्यमूर्तिर्महादेव प्रलयाग्निनिवारकः अनन्तरूपो विश्वात्मा रक्षतु नः सनातनः हेमशृङ्गी जयाध्यक्ष सप्तर्षिगणसेवितः नौकासारथिरप्रेम्य प्रलयार्णवसञ्चरः वेदसंरक्षणोद्युक्तः
हयग्रीव निग्रही ज्ञानदाता महामत्स्य सर्वभूतमहेश्वरः सत्यव्रत प्रियो देव मनुवंश प्रवर्धनः बीजराशि परित्राता सृष्टिस्थितिलयेश्वरः वासुकी पाशबद्धाक्ष महाशृङ्गविराजितः प्रलयान्तकृत् अव्यय भक्तानामभयप्रदः महालयम्बोधिनिवास मनुपालकवर्धनः मनोमन्त्राद्यगोचर मन्त्रार्थवित्कृतक्षेमः दशावतार प्रथम लोककल्याणकारकः वेदनारायणो धीर प्रज्ञारूपः पुरातनः जलौक ज्ञानरूपश्च प्रधानपुरुषेश्वरः समुद्रजलसञ्चारी प्रलयार्क समद्युतिः श्रुतिशृङ्गी वेदवेद्यः सप्तर्षिहितकारकः महाशफरवपुश्री सर्वविद्या समुद्धरः हेमवर्णप्रकाशात्मा महाकारुण्यसागरः नित्यज्ञानप्रकाशी च सर्वपापविमोचनः बीजसङ्ग्रहकृद्देव मनुपालन तत्परः युगधर्मानुपालकः प्रलयकाण्डशमनः शङ्खचक्रधरो देव कमण्डलुनिवासकः अनन्तशक्तिसम्पन्नः सर्वदेवेश्वरेश्वरः सत्ययुगावतारोऽद्य पुण्यश्लोकः परात्परः जगदाधारभूतश्च सर्वलोकहितेरतः वेदरक्षापरो विष्णुः हयग्रीव शिरोहरः ज्ञानमुद्राधर श्रीमान् सृष्टिचक्रनियामकः मत्स्यपुराणसंवेद्यः सप्तर्षि ज्ञानदायकः समुद्रालय सारथि सत्यव्रत सुहृद्वरः अनन्तरूपो विश्वात्मा नित्यमुक्तो निरञ्जनः प्रलयाग्निनिवारक शान्तसत्त्व गुणोज्ज्वलः स्वर्णशृङ्गधरो मूर्ति मनुपालक वर्धनः वेदमयधरो देव सप्तर्षि गणपालकः मनुपुत्र प्रवर्धन सकल जीव भृद्देवः प्रलयाम्भोधि सञ्चारी सत्यसङ्कल्प ईश्वरः दशावतार मूलात्मा लोकपालन दीक्षितः वेदोद्धरण संसिद्ध प्रधान पुरुषेश्वरः वासुकी पाशबद्धाक्ष महाशृङ्गी महानिधिः प्रलयार्णव मध्यस्थ सर्वभूत हृदव्ययः ज्ञानविज्ञानदाता च मोक्षमार्गानुदर्शकः मनुवंश प्रतिष्ठाता धर्मरक्षाविशारदः महासत्त्वो महावीर्यो महातेजो महामतिः मत्स्यरूपधरो विष्णु सत्यव्रत परायणः सत्यव्रतमनुत्राता श्रुतिबीजपरिग्रहः शङ्खचक्रगदाधारी प्रलयार्णवमध्यगः महाशृङ्गी हेमवर्णः सप्तर्षिगणपालकः वासुकी पाशबद्धाक्ष सर्वलोकमहेश्वरः हयग्रीवशिरोहर्ता वेदविद्याप्रवर्तकः कृतमाला तटवासी सत्ययुग प्रवर्तकः समुद्रजलसञ्चारी महाशफर विग्रहः ज्ञानमुद्राधरः श्रीमान् सर्वदेव नमस्कृतः
प्रलयान्तकृत् अव्ययः जगदाधारधारकः मनुवंश प्रतिष्ठाता धर्मसेतुः परात्परः वेदोद्धर्ता वेदवेद्यः वेदमन्त्रार्थगोचरः सकलजीवपरित्राता सृष्टिस्थितिलयेश्वरः कमण्डलुनिवासज्ञः वर्धमानवपुः प्रभुः सत्ययुगावतारोऽद्यः पुण्यश्लोकः दयाकरः नौकासारथिरक्षोभ्यः प्रलयाग्निनिवारकः सप्तर्षिज्ञानदाता च भक्तानामभयप्रदः श्रुतिबीजपरित्राता समुद्रालयसारथिः अनन्तशक्तिसम्पन्नः सर्वदेवेश्वरेश्वरः मत्स्यमूर्तिर्महादेवः प्रलयार्कसमद्युतिः नित्यज्ञानप्रकाशी च सकलपापविमोचनः हेमशृङ्गधरो विष्णु वासुकीपाशयन्त्रितः सप्तर्षिवचनस्थायी मनुपुत्रप्रवर्धनः प्रलयार्णवमध्यस्थ सर्वभूतभृदव्ययः ज्ञानविज्ञानदाता च मोक्षमार्गानुदर्शकः वेदनारायणो धीर प्रज्ञारूपः पुरातनः दशावतार प्रथम लोककल्याणकारकः जलौका ज्ञानरूपश्च प्रधानपुरुषेश्वरः सत्यधर्मप्रतिष्ठाता युगधर्मानुपालकः हयग्रीवनिहन्ता च वेदरक्षापरायणः ज्ञानमुद्राविराजितः सृष्टिचक्रनियामकः बीजराशिपरित्राता सर्वप्राणिहितेरतः कृतमालातीरवासी मनुवंशप्रतिष्ठितः कमण्डलुनिवासज्ञः शफरीरूपधारकः अनन्तरूपो विश्वज्ञः सर्वशक्तिसमन्वितः समुद्रजलसञ्चारी प्रलयार्कसमद्युतिः सत्यधर्मप्रतिष्ठाता युगप्रवृत्तिहेतुकृत् सप्तर्षिगणसंरक्षी वासुकीपाशबन्धनः प्रलयान्तकृदव्यय जगदाधारधारकः स्वर्णशृङ्गधरो मूर्ति जगत्संरक्षणोद्यतः ज्ञानविज्ञानदाता च मोक्षमार्गानुदर्शकः धर्मसेतुः परं धाम सर्ववेदमयो विभुः प्रलयार्णवमध्यस्थ सकलपापविमोचनः महाशफरवपुश्री मनुवंश प्रतिष्ठितः सकलजीवभृत्तेव सर्वलोकमहेश्वरः मन्त्रविन्मन्त्ररूपश्च ज्ञानसिद्धिप्रदायकः दशावतारमूलात्मा लोकपालनदीक्षितः श्रुतिशृङ्गी वेदवेद्यः सत्यव्रतसुरक्षकः नौकापाशधरो देव प्रलयाम्भोनिधिस्थितः हयग्रीवशिरोहन्ता वेदविद्याप्रवर्तकः ज्ञानमुद्राधर श्रीमान् सृष्टिचक्रनियामकः
बीजसङ्ग्रहकृत् देव मनुपालनतत्परः युगधर्मानुपालकः प्रलयकान्दशमनः शङ्खचक्रधरो देव कमण्डलुनिवासकः अनन्तरूपो विश्वात्मा भक्तानामभयप्रदः इति श्रीमत्स्य अवतार सहस्रनामस्तोत्रं सम्पूर्णम्। नूनं त्वं भगवान् साक्षाद्धरिर्नारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसाम्। नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतम्। न ते रविन्दाक्षपदोपसर्पणम्।